కనకమాచత్రం శ్రీ పద్మావతి సమేత కలి వెంకటేశ పెరుమాళ్ దేవస్థానం పద్మావతి తాయ నవరాత్రి తిరుమంజన ఆరంభం. ఓం షణ్ణామిత్రశంభరుణః షణ్ణామహద్దుర్యమాం షణ్ణహింద్రో బృహస్పతిః షణ్ణో విష్ణురుక్రమః నమో బ్రహ్మణే నమస్తే భయోద్భవేవ ప్రత్యక్షం బ్రహ్మాసి त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि रथं वदिष्यामि सत्यं वदिष्यामि ब्रह्मावतु तत्तत्कारभवतु अवदमां वदतत्कारम् ॐ शान्ति शान्ति शान्तिः. शन्नो मित्रशं वरुणः शन्नो भवद्धुर्यमां शन्नः बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते भायो त्वामेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं प्रथमभादिशं सत्यमभादिशं तन्मामावीदं तत्कर्तारमावीद आविर्भाम् आवीवत्तरम्. ॐ शान्ति शान्ति शान्तिः. सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनामधीतमस्तु विद्विषावहै. ॐ शान्ति शान्ति शान्तिः. यच्छाम्यारावृणीमहे गातुं यज्ञाय आदि यज्ञपदये देवी स्वस्तिरस्पुनः स्वस्तिर्मानुषेभ्यः भूद्बन्धयादिवेशतं तन्नो हस्तजुपदः चञ्चषुष्पदः. ॐ शान्ति शान्ति शान्तिः. ये जातश्रियः निर्याय श्रियं ददातु श्रियं वसानाममृतत्वमायं भवन्ति सत्यं श्रितामिदध्योने श्रिये हीनन्दश्रियामा ददाति चन्द्रशमर्धावषड्भ्युद्धं सन्दद्धं सञ्जीयते प्रजया वसुभिः एवं भेदः. ॐ महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्.